सर्वेषां भक्तजनानां क्षेमस्थैर्य विजयवीर्य अभय आयुरारोग्य ऐश्वर्य अभिवृद्ध्यर्थं धर्मार्थ काम्यमोक्ष चतुर्विध फलपुरुषार्थ सिद्ध्यर्थं मनोवांछता फलसिद्ध्यर्थं राजद्वारे सर्वकार्य अनुकूलता सिद्ध्यर्थं आरोग्य दृढ़गात्र वज्रशरीराभिवृद्ध्यर्थं लोकक्षेमार्थं श्री पद्मावती श्रीनिवास कृपाकटाक्ष सिद्ध्यर्थं कल्याण महोत्सवम् आचार्य मुखेन अद्य करिष्ये सर्वं श्री वेंकटेशार्पणमस्तु। गोविंदा गोविंदा। ओम नमो भगवत्यै कमलसुंदर्यै नमो नमः। శుభోదయం. శుభాన్ని అందించేటువంటి చక్కని శ్రీ క్రోధినామ సంవత్సరం దక్షిణాయనం వర్ష ఋతువు భాద్రపద మాసం కృష్ణపక్షంలో చక్కగా సాగుతూ ఉండేటువంటి చక్కని ఆదివారం నాడు అద్భుతమైనటువంటి అమ్మవారు మంత్రమూర్తి శ్రేష్టమైనటువంటి తమ యొక్క నిత్య తిరు కళ్యాణోత్సవ విశేషాన్ని ఈ పంచమీ తిథి పూర్వకంగా సాగుతున్నటువంటి భానువారం ఆదివారం నాడు నిర్వహించుకుంటూ భక్తులను అనుగ్రహిస్తూ అదిగో పాంచరాత్ర ఆగమ విధాన విశేషాన్ని అనుసరించి చక్కగా తమ నిత్య తిరు కళ్యాణోత్సవ విశేషాన్ని నిర్వహించుకుంటూ ఆశీర్వదిస్తున్నటువంటి మంగళకరమైనటువంటి క్షణాలు ఇవి. అదిగో అమ్మా, వెంకటేశ ప్రియే పూజ్యే క్షీరాబ్ధితనయే శుభే పద్మే రమే లోకమాతః పద్మావతి నమోస్తుతే. జగన్మాతగా విష్ణువక్షస్థలాలయ అని చక్కగా కీర్తించబడుతున్నటువంటి విష్ణుపత్ని, పద్మాసనగా పద్మహస్తగా పద్మావతిగా వెంకటేశ్వర స్వామివారి యొక్క అద్భుతమైనటువంటి ప్రియురాలుగా క్షీరాబ్ధి తనయగా ప్రకాశిస్తున్నటువంటి మాతృమూర్తి మీకు నమస్సుమాంజలులు అంటూ అదిగో కైంకర్య పరులు పాంచరాత్ర ఆగమ విధానంతో జయా సూత్రవతి సమేతంగా వేదమంత్రాల సాక్షిగా చక్కని మంగళతూర్య నాదాల మధ్య అమ్మవారు తమ నిత్య తిరు కళ్యాణోత్సవ విశేషాన్ని శుభారంభంగా అదిగో చక్కగా నిర్వహించుకుంటూ ఉన్నారు. కనులారా దర్శిద్దాం, అమ్మవారిని నోరారా కీర్తించి మనసారా స్మరించి స్వామి అమ్మవార్ల యొక్క అనుగ్రహాన్ని పొందుదాం. ఏడుకొండలవాడ వెంకటరమణ గోవింద గోవింద. చెప్పండి సార్. సహస్రదళ పద్మస్థే కోటి చంద్ర నిభాననే పద్మపత్ర విశాలాక్షి పద్మావతి నమోస్తుతే. లెక్కలేనన్ని దళాల మధ్య చక్కగా కోటి చంద్రుల కాంతితో ప్రకాశవంతమైనటువంటి ముఖాన్ని, చిరునవ్వులు చిందిస్తున్నటువంటి స్వామివారి సాక్షీభూతమైనటువంటి దివ్య సుందర విగ్రహ సాక్షిగా సాగుతూ ఉండేటువంటి కళ్యాణంలో పద్మపత్రాల్లాంటి విశాలమైన కన్నులతో మాతృమూర్తి సర్వజ్ఞురాలుగా సర్వమంగళదాయినిగా ప్రకాశిస్తూ ఉన్నది. అటువంటి తల్లి అదిగో చక్కనైనటువంటి తమ యొక్క విశేషాలను ప్రభావవంతంగా ప్రకాశవంతంగా అందిస్తున్నటువంటి ఆ శృంగారైక దేవి గో దర్శిద్దాం. శ్రీ శృంగారైక దేవి విధిముఖ సుమన కోటి కోటిరజాగ్రజనాః పునంతు మనబోధియా పునంతు విశ్వ ఆజవః జాతవేదః పవిత్రవత్ పవిత్రేణ పునాహిమా శుక్రేణ దేవతీజ్యత్ అగ్నే కృత్వా క్రతు కుమ్రను
यत्ते पवित्रमर्चिषि अग्ने विटतमन्तरा ब्रह्मतेन पुनीमहे उभाभ्यां देवसवितः पवित्रेण सवेन च इदं ब्रह्म पुनीमहे वैश्वदेवी पुनते देवजागात् यस्यैवक्वीस्तनवो वीतपृष्ठाः प्रजामटन्तस्य धमाज्येषु वयक्यस्यामपतयोरगीणां वैश्वानरोहत्यभिर्मा पुनातु पातः प्राणेन शिरोमयो भूः द्यावा पृथिवीपकसापयोभिः ऋतापदी यज्ञिजे मा पुनीतां जगद्भिस्तवितस्तिभिः परिशिष्टैर्देव मन्वभिः अग्ने दक्षैः पुनाहि येन देवा अपुनतां येनापो दिव्यङ्गसः तेन दिव्येन ब्रह्मणा इदं ब्रह्म पुनीमहे यः पावमानीरध्येति ऋडिभिस्सम्भृतकं रसं सर्वकोशपूतमस्नाति पतितं मातरिश्वना पावमानीर्यो अध्येति ऋडिभिस्सम्भृतकं रसं तस्मै सरस्वती दुहे क्षीरको सर्पिर्मधूतकं पावमाने स्वस्तिगनीः सुदगाह्यपकस्वतीः ऋडिभिस्सम्भृतो रसः ब्राह्मणेष्वमृतको हितं पावमानेऽर्ति नः इमल्लोकमथो अमुं कामान् समर्थयन्तु नः देवीर्देवैः समाभृताः पावमाने स्वस्तिगनीः सुदुघाघीकृतच्युतः ऋडिभिस्सम्भृतो रसः ब्राह्मणेष्वमृतको हितं येन देवा प्रवितेन आत्मानं पुनदेशदा तेन सहस्रसारेण पावमान्यः पुनन्तु मा राजापत्यं पवित्रं स्वतोऽद्यामपं हिरण्मयं तेन ब्रह्मविदो वयं भूतं ब्रह्म पुनीमहे इन्द्रस्य नीतिसह मा पुनातो सोमस्वस्त्या वरुणः समीच्याः यमो राजा प्रमणाभिः पुनातु मा गातवेदामोर्चकञ्चा पुनातु भूर्भुवस्सुवः तत्संयोरावृणीमहे गातुं यज्ञाय गातुं यज्ञपदके दैवी स्वस्तिरस्तु नः ऊर्ध्वञ्जिगातुभेटजं सन्नो अस्तद्विपदे सञ्चतुष्पदे ॐ शान्तिः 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 एतस्य क्रियते यज्ञं वाहनायत वै यज्ञस्य क्रियमाणस्यान्तरियन्तीत्यन्तहायन्ति पूयते वै अस्य तद् आश्विनेः वेदे दधाति अश्विनो वै ताभ्यामेव अस्मै भेदजं करोति पञ्च उपेदे दधाति भाङ्गः यज्ञः यावान् तस्मै भेदजं करोति ऋतव्याः उपेदे दधाति ऋतूनां क्लृप्यये पञ्च उपेदे दधाति पञ्च वै ऋतवः यावन्तः एव ऋतवः तान् कल्पयति समानप्रभृतय इति समाना प्रभृतयः भवन्ति समानोदर्का इति समाना उदर्काः तस्मात् समानाः ऋतवः एकेन पदेन व्यावर्तन्त इति वि आवर्तन्ते तस्मात् ऋतवः व्यावर्तन्त इति वि आवर्तन्ते प्राणभृत इति प्राणभृतः उपेति ऋतुषो एव
प्राणानिति प्राणान् दधाति तस्मात् समानाः सन्तः ऋतवः न जीर्यन्ति अथो इति प्रेति जनयति एव येन एषः वै वायुः यत् प्राण इति प्राणः यत् ऋतव्याः उपधायेत्युपधाय प्राणभृत इति प्राणाभृतः तस्मात् सर्वान् ऋतून् अन्विति वायुः यदि वरीवर्ति वृष्टिशनिरिति वृष्टिशनेः वृष्टिम् एव वेदि रुन्धे यत् एकधेत्येकधा एकम् ऋतम् वरुषेत अनुपरिहारमित्यनुपरिहारम् उत्पादयति तस्मात् सर्वान् ऋतून् वर्षति यत् उपधायत्युपाधाय वृष्टिशनिरिति वृष्टिशनेः उपदधातीत्युपदधाति तस्मात् वायुप्रच्युतेति वायु प्रच्युताः दिवः वृष्टिः ईर्तेः पशवः नानामनसैति नानामनसः खलु वै पशवः नानाव्रता इति नानाव्रताः ते अपः एव अभीति समनसैति सा यं कामयेदा अपशो स्यात् इति वयस्याः तस्य उपधायत्युपाधाय अपस्याः उपेति असंज्ञानमित्यसंज्ञानम् एव अस्मै पशुभिरिति पशुभिः करोति अपशुः एव भवति यं कामयेदा पशुमानिति पशुमान् स्यात् इति अपस्याः तस्य उपधायेत्युपाधाय वयस्याः उपेति दध्यात् संज्ञानमिति ज्ञानम् एव अस्मै पशुभिरिति पशुभिः करोति पशुमानिति पशुमान् एव भवति तदस्रः पुरस्तात् उपेति दधाति तस्मात् चत्वारि चक्षुषः द्वे इति शुक्ले इति द्वे इति कृष्णे इति मूर्धन्वतिरिति मूर्धन्वतिः भवन्ति तस्मात् पुरस्तात् मूर्धा पञ्च दक्षिणायां श्रोण्याम् उपेति दधाति पञ्च उत्तरस्यामित्युत्तरस्यां तस्मात् पश्चात् वर्षीयान् पुरस्तात् प्रवण इति पुरस्तात् प्रवणः पशुः वस्तः वयः इति उत्तर इत्युदक्षिणे अगुंसे एव प्रतीति दधाति व्याघ्रः वयः इति दक्षिणे पक्षे उपेति दधाति सिंहः वयः उत्तर इति उत्तर इत्युत्तरेः पक्षयोः एव दधाति पुरुषः वयः इति मध्ये पुरुषः पशूनाम् अधिपतिरित्यधिपतिः अव्यधमानाम् इति स्वयमातृण्णाम् इति स्वयम् आतृण्णाम् उपेति दधाति इन्द्राग्निभ्यामिति इन्द्राग्निभ्याम् वै इमौ लोकौ विधृता विधिविधृतौ अनयोः विधृत्या इति विधृत्यै अधृता इव वै एषा यत् मध्यमातिथिः वै एषा इन्द्राग्निः इति आह इन्द्राग्नि इति इन्द्राग्नि वै देवानाम् ओजो भृता विद्योजः ओजसा एव येनाम् अन्तरिक्षे तनुते धृत्यै स्वयमातृण्णामिति स्वयम् आतृण्णाम् उपेति दधाति अन्तरिक्षम् वै स्वयमातृण्येति स्वयम् आतृण्णा अन्तरिक्षम् एव उपेति धत्ते अश्वम् उपेति घ्रापयति प्राणमिति प्राणम् एव स्याहम् दधाति अश्वगति प्राजापत्यगति प्राजापत्यः वै अश्वः प्रजापतिनेति प्रजापतिना एव अग्निम् चनुते स्वयमातृण्येति स्वयम् आतृण्णा भवति प्राणानामिति प्राणानामुत्सृज्या इत्युत् सृष्ट्यै स्वर्गस्येति सुवाहकस्य लोकस्य अनुख्यात्या इत्यनुख्यात्यै देवानां वै स्वर्गमिति सुवाहकम् लोकम् यदां दिशः समिति अवलीयन्ते
एताः दिश्याः अपश्यन्नेताः उपेति अदधताताभिः वै ते दिशः अद्रगम्हन्ने यते दिश्याः दधाति दिशां विधृत्य इति विधृत्य एतसा प्राणभृत इति प्राणभृतः पुरस्तात् उपेति वै पुरुषे प्राणा इति प्राणाः नाभिः प्राणानिति प्राणान् एव पुरस्तात् धत्ते तस्मात् प्राणा इति प्राणाः ज्योतिष्मते वेदे दधाते तस्मात् वाक् ज्योतिः उत्तमेत्युत्तमा दशा उपेति दधाति दशाक्षरेति दशाक्षराः विराडिति विराट् विराडिति विराट् छन्दसां ज्योतिः ज्योतिः एव पुरस्तात् धत्ते तस्मात् ज्योतिः उपेति आस्महे छन्दाकं से पशुरो आजेम् अयोतान् बृहति उदिति अजयते तस्मात् बार्हदाः बसवः उच्यन्ते मा छन्दः इति दक्षिणता वेति दधाति तस्मात् दक्षिणापृथगिति दक्षिणा आवृतः मासाः पृथिवी छन्दः इति पश्चात् पृथगित्या इति प्रदेशिते अग्निः देवताः इति उत्तरदगित्युते तरदः ओजा वै अग्निः ओजः एव उत्तरद इत्युत्तरदः धत्ते तस्मात् उत्तरदोऽभिप्रयायेत्युत्तरदः अभिप्रयायी जयति षट्त्रिकं सदिति षट् त्रिकं सत् समिति षट्त्रिकं सदक्षरे षट्त्रिकं सत् अक्षरा बृहति बार्हदाः पशवः बृहत्या एव अस्मैः पशोन् अवेति रुन्धे बृहति छन्दसां साराज्यमिति परिधि यस्य एताः उपधीयन्त इत्युपगन्ते गच्छति स्वराज्यमिति स्वराज्यं सप्तबालखिल्या बालाः पुरस्तात् वेति दधाति सप्त पश्चात् सप्त वै शीर्षण्याः इति प्राणाः द्वौ अवाञ्चौ प्राणानामिति प्राणानां सवीर्यत्वायेति सवीर्या वायामूर्धा अशीराट् इति पुरस्तात् उपेति दधाति यन्त्रेराट् इति पश्चात् प्राणानिति प्राणान् एव अस्मै समीचः दधाति देवाः वै यत् यज्ञे अकुर्वता तत् असुराः अकुर्वता ते देवाः यज्ञाः इत्यक्ष्णया सोमीयाः अपश्यन्नेताः अन्यथा अनोच्छेदनो उच्य अन्यथा उपेति तद् असुराः नान्ववायन्नित्यनो अवायन् तदा देवाः अभवन् यदे अक्षया स्तोमीया इत्यक्षया स्तोमीया अन्यथा अनोच्छेदनोच्चान्यथा उपदधातीत्युपदधाति भ्रातृया विभूत्या इति भ्रातृया विभूत्यै भवति आत्मनाः परेति अस्या भ्रातृव्यः भवति आसोऽत्र वर्तते त्रेवर्ते इति पुरस्तात् उपेति दधाति यज्ञमुखमिति यज्ञमुखम् वै त्रिवर्तते त्रेवर्ते यज्ञमुखमिति यज्ञमुखम् एव पुरस्तादेवेति याते देव्या मे दिवि ओमा सप्तदश इति सप्तदशः इति दक्षिणतः वै व्योमे दिवि ओमा अन्नौ सप्तदश इति सप्तदशः अन्नौ एव दक्षिणतः तस्मात् दक्षिणेन अन्नौ अद्यते इति पश्चात् प्रतिष्ठेति प्रदेशा वै एकविकंस इत्येकविकंसः प्रतिष्ठित्या इति प्रदेशित्यै भान्ता पञ्चदश इति उत्तरत इत्युत्तरता वोजः वै भान्ता वोजः पञ्चदश इति पञ्चदशः वोजः
उत्तरदैत्यदरदा दत्ते तस्माद् उत्तरदोऽभिप्रयायेत्युत्तरदः अभिप्रयाये जयते प्रदोर्तिर्दिप्रा इति पुरस्ताद् उभयति दधाति द्वौ त्रिवृता विदित्रेवतौ अभिपूर्वमित्यभि यज्ञमुखैति यज्ञमुखे वेदि यातयति अभिवर्त इत्यभिवर्तः सविगुंस इति सा इति दक्षिणतान्नौ वै अभिवर्त इत्यभिवर्तः अन्नौ सविगुंस इति सा विगुंसान्नौ एव दक्षिणतः तस्माद् दक्षिणेनान्नौ अद्यते वर्षः द्वाविगुंसः इति पश्चाद् यत् विगुंसते द्वे इति तेन विराजाविति यत् द्वे इति प्रतिष्ठेति प्रदेशातेन पूर्वमित्यभिपूर्वम् अन्नाद्य इत्यन्नाद्ये प्रदेति नवदश इति नवदशा इति उत्तरद इत्युत्तरतः तस्माद् सव्यः हस्तयोः तपस्वितर इति तपस्वितरः योनिः चतुर्विगुंस इति चतुर्विगुंसः इति पुरस्ताद् उपेति दधाति चतुर्विगुंसत्यक्षरे चतुर्विगुंसति अक्षरा गायत्री गायत्री यज्ञमुखमिति यज्ञमुखमिति यज्ञमुखम् एव पुरस्ताद् देवीति यातयति गर्भाः इति दक्षिणतान्नौ वै गर्भाः अन्नौ पञ्चविगुंस इति पञ्चविगुंसान्नौ एव दक्षिणतः तस्माद् दक्षिणेन अन्नौ अद्यते ओषः तृणवैति त्रीणवः इति पश्चात् इमे वै तृणवैति त्रीणवः येषु एव लोकेषु प्रदिति संहरण इति संहरणः त्रयो विगुंस इति त्रयः विगुंसः इति उत्तरद तस्माद् सव्यः हस्तयोः सम्भार्यतर इति सम्भार्यतरः क्रतुः त्रिगुंसः इति पुरस्ताद् उपेति दधाति वाग् वै क्रतुः वाग् यज्ञमुखमिति यज्ञमुखम् एव पुरस्ताद् देवीति यातयति ब्रह्मस्य विष्टवम् चतुस्त्रिगुंस इति चतुस्त्रिगुंसः असौ वै आदित्यः ब्रह्मस्य विष्टवम् ब्रह्मवर्चसमिति ब्रह्मवर्चसम् एव दक्षिणतः तस्माद् दक्षिणार्धा ब्रह्मवर्चसितर इति ब्रह्मवर्चसितरः प्रतिष्ठेति प्रदेशात्रिगुंस इति त्रयः त्रिगुंसः इति पश्चात् प्रतिष्ठित्या त्रिगुंस इति षट् त्रिगुंसः इति उत्तरत इत्यतः सुवर्ग इति सुवागः वै लोकः नागः सुवर्गस्य इति सुवागस्य लोकस्य अग्नेः भागः असीति पुरस्ताद् वेदि दधाति यज्ञमुखमिति यज्ञमुखम् वै अग्निः यज्ञमुखमिति यज्ञमुखम् दीक्षा ब्रह्मा यज्ञमुखमिति यज्ञमुखम् प्रवर्तते त्रयवर्ते यज्ञमुखमिति यज्ञमुखम् एव पुरस्ताद् वीति यातयति नृचक्षसामिति नृचक्षसाम् असीति दक्षिणतः सुवागुंसः इति नृचक्षसः अन्नम् धाता दाताय अन्नम् अपीति दधाति तस्माद् अन्नम् अर्थे जनित्रम् त्वतां सप्तदश इति सप्तदशः सोमः इति आह अन्नम् वै जनित्रम् अन्नम् सप्तदश इति सप्तदशः अन्नम् एव दक्षिणतः तस्माद् दक्षिणेन अन्नम् अद्यते मित्रस्य भागः असीति पश्चाद् प्राण इति प्राणः वै मित्रः अपानगित्यपानः वरुणः प्राणापानामिति प्राणापानौ एव अस्मिन् दधाति दिवा वृष्टिः वाताः स्मृताः एकविगुंस इत्येकविगुंसः सोमः
इति आहा प्रतिष्ठेति प्रतिष्ठा वै एकविकंस इत्येकविकंसः प्रतिष्ठित्या इति प्रतिष्ठित्य इन्द्रस्य भागः असि इति उत्तरदै चतुर्दशः ओजः वै इन्द्रः ओजः विष्णुः ओजः क्षत्र ओजः पञ्चदश इति पञ्चदशः ఓం నమో భగవత్యై పద్మాలయాయై నమో నమః. విద్యుత్కోటిప్రకాశాం వివిధమణిగణోన్నిద్రసుస్నిగ్ధశోభాసంపత్సంపూర్ణ హారాద్యభినవ విభవాలంక్రియోల్లాసికంఠం ఆద్యాం విద్యోతమానస్మితరుచిరచితానల్ప చంద్రప్రకాశాం పద్మాం పద్మాయతాక్షీం పదనలిననమత్పద్మసద్మాం నమామి. అమ్మవారి యొక్క కళ్యాణ వైభవ విశేషాన్ని అభివర్ణిస్తూ పెద్దలు అంటారు ఒక చోట, లెక్కలేనన్ని మెరుపుల గుంపులన్నీ ఒక్కచోట చేరి అమ్మవారు ధరించినటువంటి అద్భుతమైనటువంటి వివిధ రకాలైనటువంటి మణి సమూహాల చేత తయారైనటువంటి ఆభరణ విశేషాల కాంతులను సంపూర్ణంగా బయటికి ప్రకటింపజేస్తూ ఉండగా అనేక రకాలైనటువంటి హార తారాదులతో కూడినటువంటి ఆమె అద్భుతమైన కంఠ ప్రకాశం అదిగో కనబడుతుండగా మాంగళ్య వాద్య ధ్వనుల మధ్య అదిగో అమ్మవారు స్వీకరిస్తున్నారు కళ్యాణం. గోవింద. తస్మాద్ ఉత్తరదోభిప్రయాయేత్యుత్తరదః అభిప్రయాయే జయదేవసోనాం భాగः అసి ఇతి పురస్తాద్ దధాతి యజ్ఞముఖమితి యజ్ఞముఖం వయే వసవः యజ్ఞముఖమితి యజ్ఞముఖం రుద్రాः యజ్ఞముఖమితి యజ్ఞముఖం చతుర్వికంస ఇతి చతుర్వికంసः యజ్ఞముఖమితి యజ్ఞముఖం एव पुरस्ताद् वीति यातयति आदित्यानां भागः असि इति दक्षिणतः वै आदित्याः अन्नं मरुतः अन्नं गर्भाः अन्नं पञ्चविकंस इति पञ्चविकंसः अन्नं एव उत्तरद इत्युत्तरतः धत्ते तस्माद् उत्तरदोऽभिप्रयायेत्युत्तरतः अभिप्रयाये जगति आदित्यै भागः पुरस्ताद् उपेति दधाति ओजः एव उत्तरद इत्युत्तरतः धत्ते तस्माद् उत्तरदोऽभिप्रयायेत्युत्तरतः अभिप्रयाये जयति वसोनां भागः असि इति पुरस्ताद् उपेति दधाति यज्ञमुखमिति यज्ञमुखं वै वसवः यज्ञमुखमिति यज्ञमुखं रुद्राः यज्ञमुखमिति यज्ञमुखं चतुर्विकंस इति चतुर्विकंसः यज्ञमुखमिति यज्ञमुखम् एव पुरस्ताद् वीति यातयति आदित्यानां भागः असि इति दक्षिणतः अन्नं वै आदित्याः अन्नं मरुतः अन्नं गर्भाः पञ्चविकंस इति पञ्चविकंसः अन्नं एव दक्षिणतः दत्ते तस्माद् दक्षिणेन अद्यते आदित्ये भागः असि इति पुरस्ताद् उपेति दधाति असि इति पश्चात् प्रतिष्ठेति प्रतिष्ठा वै अदितिः प्रतिष्ठेति प्रतिष्ठा पूषा प्रतिष्ठेति प्रतिष्ठा त्रिणव इति त्रिणवः प्रतिष्ठित्या इति प्रतिष्ठिते देवस्य सवितुः भागः असि इति उत्तरत इत्युत्तरतः ब्रह्मा वै देवः सविता ब्रह्मा
बृहस्पतिः ब्रह्मा चतुष्टोमैति चतुः ब्रह्मवर्चसमिति ब्रह्मा वर्चसाम् एव उत्तरत इत्युत्तरदा धत्ते तस्मात् उत्तर इत्युत्तरः अर्थः ब्रह्मवर्चसिधर इति ब्रह्मवर्चसि सावित्रवतीति सावित्रावती भवति प्रसूत्या इति तस्मात् ब्राह्मणानाम् उदीची शनिः प्रसूतेति धर्त्रा चतुष्टोम इति चतुः स्तोमः इति पुरस्तात् उपेति दधाति यज्ञमुखमिति यज्ञमुखम् वै धर्त्रः मुखमिति गच्छामुखं चतुष्टोमैति चतुः स्तोमः यज्ञमुखमिति यज्ञमुखम् एव पुरस्तात् भीति यावानां भागः असि इति दक्षिणतः मासाः वै यावाः अर्धमासा मासाः यावाः तस्मात् दक्षिणावर्त इति दक्षिणा आवर्तः मासाः अन्नं वै यावाः अन्नं प्रजा इति प्रजाः अन्नं एव दक्षिणतः धत्ते तस्मात् दक्षिणेन अद्यतेर्भूणां भागः असि इति पश्चात् प्रतिष्ठित्या विवर्त इति विवर्तः अष्टाचत्वारिकं स इत्यष्टा चत्वारिकं सः इति उत्तरत इत्युत्तरतः अनयोः लोकयोः सवीर्यत्वायेति सवीर्यत्वाय तस्मात् इमौ लोकौ समावद्वीर्याविति समावदे वीर्यौ यस्य मुख्यावती पुरस्ताद् उपधीयन्त इत्युपधीयन्ते मुख्यः एव भवति यदि अस्य मुख्यः जायते यस्य अन्नवतीरित्यन्न दक्षिणतः अत्ति अन्नं येति अस्य अन्नाद इत्यन्न अधः जायते यस्य प्रतिष्ठावतीरिति प्रतिष्ठावतीः पश्चात् प्रतीति एव तिष्ठति यस्य ओजस्वतेः उत्तरत इत्युत्तरतः ओजस्वी एव भवति येति अस्य ओजस्वी जायते अर्कः एषः यद् अग्निः तस्य एतत् एव स्तोत्रम् एतत् सहस्रम् यत् एषा विधेति विधा विधीयत इति विधीयते अर्के एव अर्क्यम् अनुवीति धीयते अत्ति अन्नं येति अस्य अन्नाद इत्यन्न अदा जायते यस्य एषा विधेति विधा विधीयत इति विधीयते यः ऊच्छेनाम् एवं वेद सृष्टिः उपेति दधाति यथा सृष्टम् एव अवेति रुन्धे न वै इदं दिवा न नक्तम् आसीत् अव्यावृत्तमित्यवि ते देवाः एताः व्युष्टिरिति अपश्यन्नेताः उपेति अदधता ततः वै इदं वीति औच्छते यस्य एताः उपधीयन्त इत्युपधीयन्ते वीति एव अस्मै उच्छति अथो इति तमः एव अपेति हतेः अग्नेः जातान् प्रेति नुदानः सपत्नान् इति पुरस्तात् उपेति दधाति एव भ्रातृजान् प्रेति नुदते सहसा जातान् इति पश्चात् जनिष्यमानान् एव प्रतीति नुदते चतुश्चत्वारिकं स इति चतुश्चत्वारिकं सः स्तोमः इति दक्षिणतः ब्रह्मवर्चसमिति ब्रह्मवर्चस वै चतुश्चत्वारिकं स इति चतुश्चत्वारिकं सः ब्रह्मवर्चसमिति ब्रह्मा एव दक्षिणतः धत्ते तस्मात् दक्षिणः अर्धः ब्रह्मवर्चसीधर इति ब्रह्मवर्चसीधरः षोडशः स्तोमः इति उत्तरत इत्युत्तरतः ओजः वै षोडशः ओजः एव उत्तरतगित्युत्तरतः धत्ते तस्मात् उत्तरतोऽभिप्रयायीत्य
उत्तरतः अभिप्रयायी जयति वज्रः वै चतुश्चत्वारिकं सैति चतुः वज्रः षोडशः यते येते इति इष्टके इति उपदधातीत्युपदधाति जातान् च एव जनिष्यमानान् च भ्रातृयान् प्रणुद्येति प्राणुद्य वज्रम् अनुप्रेति तृच्चये पुरीषवतीमिति पुरीषावती मध्ये उपेति दधाति पुरीषं वै मध्यम् आत्मनः सात्वानमिति सा आत्मानम् एव अग्ने चिनुते सात्मेति सा आत्मा ఓం నమో భగవత్యై సౌందర్యదేవతాయై నమో నమః. అద్భుతమైనటువంటి వికసించినటువంటి పద్మంలోనికి దిగివచ్చినటువంటి దివ్య సౌందర్యమూర్తి, కృపారసంతో నిండినటువంటి అద్భుతమైన కన్నుల నుంచి జాలువారే దృష్టులతో సమస్తమైనటువంటి దేవతా నికరాన్ని, భక్తగణాన్ని అలవోకగా ఆశీర్వదించి అనుగ్రహిస్తూ సిద్ధనాయకులైనటువంటి ఆ భగవంతుని యొక్క హృదయంలో నివాస స్థానాన్ని కలిగినటువంటి దివ్య మూర్తిమంతమైన స్ఫూర్తివంతమైనటువంటి స్వరూపంతో స్వామి యొక్క తపశ్శక్తి ప్రభావంతో మంత్రమూర్తిగా ఆవిర్భవించినటువంటి పద్మావతీదేవి సరసిజ నిలయగా అద్భుతమైనటువంటి సౌభాగ్య చక్రాన్ని భక్తులకు అందిస్తూ వారు కోరుకున్నటువంటి సమస్తమైన కామనలను ఆశీర్వదించి అనుగ్రహిస్తూ పాంచరాత్ర ఆగమ విధాన విశేషాన్ని అనుసరించి భక్త్యోపచారాది విశేషాలను సేవలను అందుకొని కైంకర్య పరుల ద్వారా అదిగో మంగళతూర్య నాదాల మధ్య, వేద మంత్రాల మధ్య అమ్మవారు తన యొక్క పరమాత్మ స్వరూప వైభవాన్ని ప్రకటిస్తూ చక్కగా సాంబ్రాణి పరిమళాలతో కూడినటువంటి చక్కని తిరు కళ్యాణ మండపంలో సర్వైశ్వర్య ప్రదాత్రిగా అద్భుతమైనటువంటి శృంగార సార శోభగా వెలుగుతూ సాధు బృందాల చేత చక్కగా స్నిగ్ధభావంతో కూడినటువంటి దివ్య మాతృమూర్తి సింధురాజాత్మభూత మీకు నమస్సుమాంజలులు సచ్చిదానంద స్వరూపిణి అని అమ్మవారిని కీర్తిస్తూ ఉండగా మాంగళ్య రూపంలో చక్కగా అన్ని ఆరాధనలు అందుకొని అదిగో ఘృత నీరాజనాన్ని చక్కగా స్వీకరిస్తూ సంభావనీయానుపమిత మహిమాం సచ్చిదానంద రూపిణిగా మాంగళ్య ధారణ స్వీకరిస్తూ ఉన్నారు. పద్మావతీ రమణ గోవింద प्रतिष्ठित्या इति प्रतिष्ठित्यैर्जमानस्व भनस्व भमान कल्याणाः.
జయలక్ష్మీ వరలక్ష్మీ జయలక్ష్మీ వరలక్ష్మీ సంగ్రామ వీరలక్ష్మీ జయలక్ష్మీ వరలక్ష్మీ సంగ్రామ వీరలక్ష్మీ జయలక్ష్మీ వరలక్ష్మీ సంగ్రామ వీరలక్ష్మీ ప్రియురాలవై హరికి బెరసితివమ్మా అమ్మా జయలక్ష్మీ వరలక్ష్మీ సంగ్రామ వీరలక్ష్మీ ప్రియురాలవై హరికి బెరసితివమ్మా అమ్మా జయలక్ష్మీ వరలక్ష్మీ సంగ్రామ వీరలక్ష్మీ ప్రియురాలవై హరికి బెరసితివమ్మా పాలజల నిధిలోని పసనైన మీగడా పాలజల నిధిలోని పసనైన మీగడా పాలజల నిధిలోని పసనైన మీగడా మేలిమి తామెరలోని మిన్సువాసనా పాలజల నిధిలోని పసనైన మీగడా మేలిమి తామెరలోని మిన్సువాసనా నీలవర్ణునురముపై నిండిన నిధానమవై నీలవర్ణునురముపై నిండిన నిధానమవై ఏలేవు లోకములు మమ్మేలవమ్మా ఏలేవు లోకములు మమ్మేలవమ్మా అమ్మా జయలక్ష్మీ వరలక్ష్మీ సంగ్రామ వీరలక్ష్మీ ప్రియురాలవై హరికి బెరసితివమ్మా చందురుతోడ పుట్టిన సంపదల మెరుగవు కందువ బ్రహ్మల కాచే కల్పవల్లివో చందురుతోడ పుట్టిన
रश्मिः इति एव आदित्यम् असृजता प्रेतिरिति प्राइतिः इति धर्मम् अन्वितिरित्यनो इति दिवं सन्धिरिति सान्धिः इति अन्तरिक्षं प्रतिधिरिति प्रतिधिः इति पृथिवीं स्तम्भ इति स्तम्भः इति वृष्टिं प्रवेति प्रावा इति अहः नुवेत्यनु वा इति रात्रिं वशिके इति वसून् प्रकेत इति प्राकेतः इति रुद्रान् सुदीतिरिति सुदीतिः इति आदित्यान् ओजः इति पितॄन् तन्तुः इति प्रजा इति प्राजाः प्रतनाकान् इति पशून् रेवते इति ओषधीः अभिजिदित्यभिजित् असियुक्तग्रावेति युक्ता ग्रावाः इन्द्राय स्वाहा इन्द्रं जन्वा इति एव दक्षिणतः वज्रं वरीति औहते अभिजित्या इत्यभिजित्यैः ताः प्रजा इति प्राजाः अपप्राणा इत्यपप्राणाः असजता तासो अधिपतिरित्यधिपतिः असि इति एव प्राणमिति प्राणम् अदधातयन्ता इति अपानमित्यपानम् सर्प इति सर्पः इति चक्षुः वयोधा इति वयधाः इति श्रोत्रं ताः प्रजा इति प्राजाः प्राणतीरिति प्राणतीः अपानतीरित्यपानतीः पश्यन्तीः शृण्वतीः नामिथुनी अभवन्नेतासो त्रिवृते त्रिवृते असि इति एवामिथुनम् अददातेताः प्रजा इति प्राजाः मिथुनी पूर्णाहुतिमुत्तमाञ्जुहोति सर्वं वै पूर्णाहुतिः सर्वमेवाप्नोति सर्वं वै पूर्णाहुतिः अर्यामेव प्रतिष्ठति नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् स्वाहा महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात् स्वाहा